उवाच अभयं सत्त्वसंशुद्धिर्ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तपार्जवम् अहिंसा सत्यमक्रोधस्त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुपम् मार्दवम् वीरचापलम् तेजक्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदम् दैवीम् अभिजातस्य भारत दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानम् चाभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निबद्धाय सुरीमता मासु च सम्पदम् दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतः सर्वौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्ता आसुरम् पार्थ मे शृणु प्रकृतिम् च निवृत्तिम् च जनाना विदुरासुराः न शौचम् नापि चाचारो न सत्यम् तेषु विद्यते असत्यम् अप्रतिष्ठम् ते जगदाहुरनीश्वरम् अपरस्परसम्भूतम् विमन्यद्कामहैतुकम् एताम् दृष्टिम् अवष्टभ्या नष्टात्मानो अल्पबुद्धयः प्रभवन्ति उग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरम् दम्भमानमनान्विताः मोहात् गृहीत्वा सद्ग्रामान् प्रवर्तन्ते अशुचिव्रताः चिन्तामपरिमेयाम् च प्रलयान्तामुपाश्रिताः कामोपभोगपरमा एतावद्इति निश्चिताः आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमम् प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुरनिष्ये चापरानपि ईश्वरोऽहम् अहम् भोगी सिद्धोऽहम् बलवान् सुखी आद्यो अभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्य इति अज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविताः स्तब्धा जनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारम् बलम् दर्पम् कामम् क्रोधम् च संश्रिताः मामात्मबलदेवेषु प्रद्विषन्तोऽप्यसूयकाः तानहम् विशतः क्रूरान् संसारेषु नराधमान् क्षिपामि रजस्रमश्नुमान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्ति अधमाम् गतिम् त्रिविधम् नरकस्येदम् द्वारम् नाशनमात्मनः कामम् क्रोधस्तथा लोभस्तस्मादेतत्त्रयम् त्यजेत् एतैर्विमुक्त कौन्तेय समो द्वारैस्त्रिभिर्नरः आचरति आत्मनः श्रेयस्ततो याति पराम् गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न शास्त्रविधिमाप्नोति न सुखम् न पराम् गतिम् तस्मात् शास्त्रम् प्रमाणम् ते कार्यकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तम् कर्म कर्तुम् इवार्हसि। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। अथ 17